எப்படி இந்த காலேஜ் யூனிவர்சிட்டியில் செமினார்கள்லாம் நடத்துகிறாளோ அது மாதிரி நிறைய சபைகள்லாம் நடத்தி நிறைய ரிசர்ச் எல்லாம் பண்ணி வேதங்கள் நமக்காக வந்திருக்கு. வேதாகா சர்வஹிதார்த்தாய, அந்த வேதங்களை சரியான முறையில் பாதுகாத்து வித்யை ரட்சிப்போம், வித்வான்களை போஷிப்போங்கிற நல்ல உத்தேசத்தோடு இந்த காரியக்கிரமங்கள் மேன்மேலும் வருஷா வருஷம் ஒவ்வொரு ப்ரோக்ராம் இது மாதிரி செலக்ட் பண்ணி எடுத்துட்டு இந்த ரிக்வேத பிரச்சாரம், வேத பிரச்சாரம்காக எல்லாரும் சேர்ந்து வேலை பண்ணி எந்த ஒரு உத்தேசத்துக்காக பெரியவா அந்த காலத்தில் 17 ரூபாயிலேருந்து ஆரம்பித்து நட்சத்திர காணிக்கைன்னு ஆரம்பித்து அவளுக்கெல்லாம் பிரசாதங்கள்லாம் அமிச்சு அப்படி ஒரு சமுதாய இயக்கமாக இதை பண்ண. அதனால எல்லாரும் ஈடுபட்டுக்கணும், அதில் எல்லாரும் ஈடுபட்டுக்கணுங்கிறது தான் ஆஸ்திகா. எல்லாருமே இந்த வேத வித்தியை வளர்க்கறதுல, சாஸ்திர வித்தியை வளர்க்கறதுல ஈடுபடணும். ஹர ஹர நம பார்வதி பதயே ஹர ஹர மகாதேவ. अथ तृतीयाष्टके तृतीयोऽध्यायः। श्रीगुरुभ्यो नमः। हरिः ओम्। इन्द्रत्वा त्वा वृषभं वयं सुते सोमे हवामहे यते हवामहे सपाहि पाहि मध्वो अन्धसः इत्यन्धसः इन्द्रक्रतुविदं सुतं क्रतुविदं सुतं सोमं हर्यपुरुस्तुतेति पुरुस्तुता पिबा वृषस्वतातृपिं ततृपिमिति ततृपिम् इन्द्रप्राणाः नो धितावानं यज्ञं धितवानमिति धितावानं यज्ञं विश्वेभिर्देवेभिः तिरस्तवान विश्वत इति विश्वते इन्द्रसोमाः सुता इमे तव प्रयन्ति सत्पते इति सत्पते क्षयं चन्द्रास इन्दवः इति इन्दवः दधिष्वा जठरे सुतं इन्द्रवरेण्यमिति वरेण्यं तव द्युक्षास इन्दवः इति इन्दवः गिर्वाणः पाहिनाः न सुतं मधोर्धाराभिरज्यसे इत्यज्यसे त्वादातमिति त्वादातं यद्यशाः यश इति यशाः अभिद्युम्नानि वनिन इन्द्रं सजन्ते अक्षितेत्यक्षिता पीत्वी सोमस्य ववृध इति ववृधे अर्वावतो न आगाहि परावतश्च परावत इति परावताः च वृत्रहन् इति वृत्रहन् इमाजुषस्व नः नो गिराः गिर इति गिराः गिरन्तरा
अन्तरापारावतम् परावतमर्वावतम् परावतमिति परावतम् अर्वावतम् च अर्वावतमित्यर्वावतम् च हूयसे हूयस इति हूयसे इन्द्रे हतत आगाहि आतून इन्द्रमद्यघुवानः हुवानः सोमः पीतजे सोमः पीतज इति सोमः पीतजे हरिभ्याम् याहि हरिभ्यामिति हरिभ्याम् याह्यद्रिवः अद्रिवयत्यद्रिवः सप्तो होता होता अहनः ऋत्विजाः ऋत्विजस्तिस्थिरे तिस्थिरे बर्हिः बर्हिरा आनुषक आनुषगित्या आनुषक अयुज्रणन् प्रातः प्रातरद्राजः अद्राज इत्यद्राजः इमा ब्रह्म ब्रह्म ब्रह्मवाहः ब्रह्मवाहः क्रियन्ते ब्रह्मवाह यदि ब्रह्मवाहः क्रियन्त आबर्हिः आबर्हिः बर्हिः सीद सीदेति सीद वीहि शूर शूरपुरोलाशम् पुरोलाशमिति पुरोलाशम् रारन्धि सवहनेषु ररन्धीति ररन्धि सवानेषु नः न येषु येषु स्तोमेषु स्तोमेष वृत्रहन् वृत्रहन्निति वृत्रहन् उक्थेष्विन्द्र इन्द्रगिर्वणः गिर्वन इति गिर्वणः मदयः सोमपा सोमपामुरुम् सोमपामिति सोमपा पुरुम् रिहन्ति रिहन्ति शबासः शबासस्पतिम् पतिमिति पतिम् इन्द्रम् वत्सम् वत्सन्न न मातराः मातर इति मातराः समन्दस्व मन्दस्वाहि ह्यन्धासः अन्धासो राधासे राधासे तन्वा तन्वा महे मह इति महे न स्तोतारम् स्तोतारम् निदे निदे करः कर इति करः वयमिन्द्र इन्द्रत्वायवाः त्वायवो हविष्मन्तः त्वायव यदि त्वायवाः हविष्मन्तो जरामहे जरामः इति जरामहे उत त्वम् त्वमस्मयुः अस्मयुर्वहसो अस्मयुरित्यस्मयुः वसो इति वसो मारे आरे अस्मत् अस्मद्वि विमुहुमुचः मुचो हरिप्रिया हरिप्रियार्वाङ् हरिप्रियेति हरिप्रिया अर्वाङ् याहि याहीति याहि इन्द्रस्वधावः स्वधावो मत्स्व स्वधावयति स्वधावः मत्स्वेह इहेतीह अर्वाञ्छन्त्वा त्वा सुखे सुखे रथे सुख इति सुखे रथे वहाताम् वहातामिन्द्र इन्द्रकेशिना केशिनेति केशिना घृतस्नो बर्हिः घृतस्नो इति घृतास्नो बर्हिरासदे आसद इत्यासदे उपानः सुतमागाहि सोमामिन्द्र इन्द्रगवा आशिरम् गवा आशिरमिति गो आशिरम् हरिभ्याम् यः हरिभ्यामिति हरिभ्याम् यस्ते ते अस्मयुः अस्मयुरित्यस्मयुः तमिन्द्र इन्द्रमदम् मदमागाहि आगाहि बर्हिष्ठाम् बर्हिष्ठाम् ग्रावाभिः बर्हिस्थामिति बर्हिस्थाम् ग्रावाभिः सुतम् ग्रावाभिरिति ग्रावाभिः सुतमिति सुतम् कुविन्नो वस्य अस्य तृप्नवाः तृप्नव इति तृप्नवाः इन्द्रमित्था इत्था गिराः गिरो मम ममाच्छ अच्छ आगुः अगुरिषिताः इषिता इतः इत इतीतः आवृते सोमः पीतये आवृत इत्यावृते सोमः पीतय इति सोमः पीतये इन्द्रम् सोमस्य सोमस्य पीतये पीतये स्तोमैः स्तोमैरिह इह हवामहे हवामः इति हवामहे उक्षेभिः कुपित् कुपितागमहत् आगमदित्यागमहत् इन्द्रसोमाः सुता इमे तान् दधिष्व दधिष्व शतक्रतो शतक्रतो इति शतक्रतो
जठरे वाजिनीवसो वाजिनीवसो इति वाजिनीवसो विद्माहि हित्वा त्वा धनञ्जयम् वाजेषु धनञ्जयमिति धनञ्जयम् वाजेषु दधृशम् कवयति कवे अधा ते सुम्नमीमहे ईमह इति ईमहे इममिन्द्रगवाशिरम् गवाशिरमिति को आशिरम् यवाशिरम् च यवाशिरमिति यवाशिरम् च नः पिबेति पिब आगत्य वृषाभिः आगत्य वृषाभिः सुतम् वृषाभिरिति वृषाभिः सुतमिति सुतम् तुभ्येत् इन्द्रस्वे स्वोक्ये ये सोमम् चोदामि पीतजे पीतज इति पीतजे एष रारन्तु ते ररन्त्विति ररन्तु ते हृदि त्वाम् सुतस्य पीतजे प्रत्नमिन्द्र हवामहे यते हवामहे कुशिकासो अवस्यवयत्यवस्यवाः आयाहि याह्यर्वाङ्गुपाबन्धुरेष्ठाः बन्धुरेष्ठास्तप बन्धुरेष्ठा इति बन्धुरेष्ठाः तवेद् इदनु अनुप्रतिवाह प्रतिवः सोमपेयम् प्रतिपयति प्रतिवाह सोमपेयमिति सोमपेयम् प्रजासखा आजावे विमुच मुचोप बर्हिस्त्वामिमे हव्यवाहो हवन्ते हव्यवाहयते हव्यवाहाः हवन्तयते हवन्ते आयाहि याहि पूर्वेरते अतिचर्षणीः चर्षणीरार्यः अर्य आशिषाः आशिष आशिष इत्याशिषाः उपहनः नो हरिभ्यामिति हरिभ्याम् इमाहि हित्वा त्वामतजाः स्तोमतष्टा इन्द्र स्तोमतष्टा इति स्तोमतष्टाः इन्द्र हवन्ते सख्यम् जुषाणाः जुषाणा इति जुषाणाः आणाः नो यज्ञम् नमो वृधम् सजोषाः नमो वृधमिति नमः वृधम् सजोषा इन्द्र सजोषा इति सजोषाः इन्द्रः देव हरिभिर्याहि हरिभिरिति हरिभिः याहि तूयमिति तूयम् अहम् हि हित्वा त्वामतिभिः मतिभिर्जोहवीमि मतिभिरिति मतिभिः जोहवीमि घृतप्रहजाः सधमादे घृतप्रहजा इति घृतप्रहजाः सधमादे मधूनाम् सधमादयति सधमादे मधूनामिति मधूनाम् आच त्वामेता वृषाणा वह आतो हरि सखा आया हरि इति हरि सखा आया सुधुरा स्वङ्गा सुधुरेते सुधुरा स्वङ्गेते सुअङ्गा धानावदिन्द्राः धानावदति धानावहत् इन्द्रः सवहनम् जुषानः सखा सख्योः शृणवद्वन्दहनानि वन्दनानीति वन्दहनानि कुविन्मा मा गोपाम् करासे जनस्य कुविद्राजानम् मघवन् मघवन्निति मघवन् ऋजेशिन् कुविन्मा ऋषिम् पपिवांसम् सुतस्य पपिवांसमिति पपिवांसम्
सुतस्य कुवित् कुविन्मे मे वस्वाः वस्वोः अमृतस्य शिक्षाः शिक्षा इति शिक्षाः त्वा बृहन्ताः बृहन्तो हराजः हराजो युजानाः युजाना इन्द्रसधमादाः सधमादो वहन्तो सधमादगिते सधमादाः वहन्त्विति वहन्तो प्रये ये द्विता दिवः दिवरञ्जन्ते रञ्जन्त्याताः आताः सुसंमृष्टासः सुसंमृष्टासो वृषभस्य सुसंमृष्टास इति सुसंमृष्टासः वृषभस्य मूराः मूरा इति मूराः इन्द्रपिब वृषाधूतस्य वृषाधूतस्य वृष्णाः वृषाधूतस्येति वृषधूतस्य वृष्ण आयम् यन्त्रे ते श्येनः श्येन उशते जभारेति जभार यस्य मदे च्यावयसि च्यवयसीति च्यवयसि प्रकृष्टेः कृष्टेर्यस्य यस्य मदे गोत्रा पवर्थेति पवर्थ शुनम्हो वेम मघवानमिन्द्रमस्मिन् भरे ददामं वादः साधौ शृण्वन्तमग्रमोदये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् अयन्ते ते अस्तु हर्यतः सोमाः सोम हरेभिः सुतः हरेभिरिति हरिभिः सुत इति सुतः जुषाण इन्द्र हरेभिर्नः हरेभिरिति हरिभिः न आगाहि गह्यातिष्ठ तिष्ठ हरिहितम् रथमिति रथम् हर्यन्नुषसम् उषतः अर्चयः सूर्यम् हर्यन्नः रोचयः अरोचयजित्यः रोचयः विद्वांसि चिकित्वान् हर्यश्व वर्धसे हर्यश्वेति हरि अश्व वर्धस इन्द्र विश्वा अभिश्रियाः सृज इति सृजाः द्यामिन्द्राः इन्द्रो हरिधायसम् पृथिवीम् हरिधायसमिति हरिधायसम् पृथिवीम् हरिवर्पसमिति हरिवर्पसम् अधा आरजद्धरितोः हरितोर्भूरि भोजानम् ययोरन्तः अन्तर्हरिः हरिश्चरहत् चरदिति चरहत् यज्ञानो हरितः हरितो वृषा विश्वमाभाति भाति रोचनमिति रोचनम् हर्यश्वो हरिहितम् हर्यश्व इति हरि अश्वः हरिहितम् धत्त आयुधमावज्रम् वज्रम् हरिमिति हरिम् इन्द्रो हर्यन्तमर्जुनम् वज्रम् शुक्रैरभिवृहृतमित्यभिवृहृतम् अवृणोद्धरेभिः हरेभिरद्रेभिः हरिभिः अद्रेभिः अद्रेभिरित्यद्रेभिः उद्गाः गाहरेभिः हरेभिराजत हरेभिरिति हरिभिः आजत आमन्द्रैः इन्द्र हरेभिर्याहि हरेभिरिति हरिभिः याहि मयूरारोमभिः मयूरारोमभिः मा त्वा केचित् छिन्नि नियमन् विन्न न पाशिनाः पाशिनोति अधन्वे एव तान् धन्वेवेति धन्व इव ताम् ईहि वृत्रखादो बहलम् रुजः वृत्रखादयते वृत्रखादः बलम् रुजः बलम् रुजयते बलम् रुजः पुराम् धर्मो
अपामजः अजयित्यजः स्थाता रथस्य हर्योरभिस्वरे अभिस्वर इन्द्राः अभिस्वरयत्यभिस्वरे इन्द्रो दृढा चिदारुजः आरुजचित्या आरुजः गम्भीरा उदधीङ्ग्रीव क्रतुम् उदधीनिवेत्युदधीन् इव क्रतुम् पुष्यसि गा इव गायुवेदिगाः इव प्रसुगोपाः सुगोपा यपासम् सुगोपा इति सुगोपाः यपासम् धेनवो यथा ह्रदम् कुल्या इवाशत कुल्या इवेति कुल्याः इव आशतेत्या आशत आनाः तुजम् रजम् भरांशम् अंशन्न न प्रतिजानत इति प्रतिजानते वृक्षम् पक्वम् फलमङ्कीव अङ्कीव धूनिः अङ्कीवेत्यङ्की इव धूनिः इन्द्र सम्पारणम् वसु सम्पारणमिति सम्पारणम् वस्विति वसु स्वयुरिति स्वयुः इन्द्रस्वराट् स्वराळहसि स्वराळिति स्वराट् स्मद्दिष्टिः स्वयः शस्तरः स्मद्दिष्टिरिति स्मद्दिष्टिः स्वयः शस्तरगिति स्वजाशः तरः सवा आवृधानः वावृधान ओजसा अवृधानयते ववृधानः ओजसा पुरुष्टुत भव पुरस्तुते ते पुरस्तुत भव आनः नः शुश्रवस्तमयते शुश्रवाः तमः युध्नस्य ते वृषभस्य स्वराजा उग्रस्य स्वराडयति स्वराजाः उग्रस्य यूनाः योनस्थवीरस्य घृष्वेरिति घृष्वेः अजोर्यतो वज्रिणो इन्द्रश्रुतस्य महतो महानीति असि महिषवृष्ण्येभिर्धनस्पृदुग्र उग्रसः मानः सह मानो अन्यानित्यन्यान् एको विश्वस्य भुवनस्य राजा सः स योधया च क्षयया च जनानिति जनाहन् मात्राभिरिचे रोचमानः प्रदेवेभिः देवेभिर्विश्वतः विश्वतो अप्रातीतः इत्यप्रातीतः मज्मना दिवः दिव इन्द्रः पृथिव्याः पुरोर्महः महो अन्तरिक्षात् ऋजीषी उरुङ्गाभीरम् जनुषाभि अभ्यो उग्रम् विश्वव्याहतसमिति विश्वाव्याहतसम् अवतम् मतीनामिति मतीनाम् इन्द्रम् सोमासः पृथिवी सुतासाः पृथिवीति पृथिवी सुतासः समुद्रम् न स्रवताः स्रवत आविशन्ति विशन्ते ते विशन्ते यम् सोमहमिन्द्र पृथिवीद्या वा गर्भम् न माता बिभृतस्त्वायेति त्वाया तन्त्वे ते हिन्वन्ति तमूते ऊहुङ्गित्यो ते मृडन्त्यध्वर्यवाः अध्वर्यवो वृषभपातवा ऊङ्गित्यो मरुत्वा इन्द्रवृषभः वृषभो रणा आय पिब
पिबा सोमम् सोममनुष्वधम् अनुष्वधम् मदाय अनुस्वधमित्यानुस्वधम् मदाजेति मदाय आसिञ्जस्व सिञ्चस्व जठरे जठरे मध्वाः मध्वा ऊर्मिम् त्वम् राजा राजा असि असि प्रतिभाः प्रतिभः सुतानाम् प्रतिभ इति प्रतिभाः सुतानामिति सुतानाम् सजोषा इन्द्र सजोषा इति सजोषाः इन्द्रसगानः सगानो मरुद्भिः सगान इति सगानः मरुद्भिः सोमम् मरुद्भिरिति मरुद्भिः सोमम् पिब वृत्रः वृत्रः शूर वृत्रहेति वृत्रः शूरविद्वान् विद्वानिति विद्वान् दहि शत्रून् शत्रूङ्रप अपमृधाः मृधो नुदस्वाथ अथाभाजम् अभाजम् कृणिः विश्वताः विश्वतो नः नयति नः उत ऋतुभिः ऋतुभिर्ऋतुपाः ऋतुभिरित्रतुभिः ऋतुपाः पाहि ऋतुपायित्रतुपाः पाहि सोमम् सोममिन्द्र इन्द्रादेवेभिः देवेभिः सखेभिः सुतम् सखेभिरिति सखेभिः सुतन्नाः नयति नः याम् आभाजः अभाजो मरुताः मरुतो ये त्वानु अन्वहन् अहन् वृत्रमताधुः अताधुस्तुभ्यम् तुभ्यमोजाः ओजयत्योजाः ये त्वाहिहत्ये अहिहत्ये मघवन् अहिहत्य इत्याहिहत्ये मघवन्नवर्धन् मघवन्तिति मघवन् अवर्धन्ये ये शाम्बरे हरिवः हरिवो ये हरिवयते हरिवः ये गविष्टाविति गो इष्टौ ये त्वा नूनमनुमदन्ति अनुमदन्ति विप्राः अनुमदन्तीत्यानुमदन्ति विप्राः इन्द्रसोमम् सगानः सगानो मरुद्भिः सगान इति सगानः मरुद्भिरिति मरुद्भिः मरुत्वन्तम् वृषभम् वा आवृधानम् वावृधानमकहवारिम् ववृधानमिति ववृधानम् अकहवारिम् दिव्यम् अकावारिमित्यकावारिम् दिव्यम् शासमिन्द्रम् इन्द्रमितीन्द्रम् विश्वासाहमवहसे विश्वसहमिति विश्वासहम् अवासे नूतनायोग्रम् उग्रम् सहोदामिति सहोदाम् इह तम् हुवेमेति हुवेम सद्योः अजातः जातो वृषभः कनीनाः प्रभर्तुमिति प्रभर्तुम् आवदन्धासः अन्धातः सुतस्येति सुतस्य साधोः पिब प्रतिकामम् प्रतिकाममिति प्रतिकामम् यथा ते रसा आशिरः प्रथमम् रसा आशिर इति रस आशिरः प्रथमम् सोम्यस्येति सोम्यस्य यज्जायाथास्तत् ततः आहारस्य अस्य कामेंशोः अंशोः पीयूषमपिबः अपिबो गिरिस्थामिति गिरिस्थाम् तन्ते ते माता परियोषा जनित्री महः पितुर्दमे दम आसिञ्चदग्रे अग्र इत्यग्रे उपस्थाय उपस्थायेत्युपस्थाय मातरमन्नम् अवश्यमभिसोमम् सोममूधाः ऊधयित्यूधाः प्रजावयन्नचरत् प्रजवयन्निति प्रजवयन् अचरद्वृत्साः वृत्सो अन्यान् महानि चक्रे
चक्रे पुरुधप्रहदेकः पुरुधप्रहदेक इति पुरुधप्रहदेकः उग्रस्तूराशाट् तुराशालभिभूत्योजाः अभिभूत्योजा यथा वशम् अभिभूत्योजायत्यभिभूति ओजाः यथा वशम् तन्वम् यथा वशमिति यथा वशम् तन्वम् चक्रे चक्र एषः एष इत्येषः त्वष्टा रवीन्द्राः इन्द्रो जनुषा जनुषा अभिभूय अभिभूयामुष्य अभिभूयेत्यभिभूय आमुष्य सोमम् आमुष्येत्यामुष्य सोमहमपिबत् अपिबच्चमूषु चमूष्विति चमूषु शुनम् होवे मघवा आनमिन्द्रामस्मिन् भरे ततामम् वाजः सातौ शृण्वन्तमुग्रमूतये समत्स्वघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् शंसा महामिन्द्रम् इन्द्रम् यस्मिन् विश्वाः विश्वा आकृष्टजाः आकृष्टजाः कृष्टयः सोमपाः सोमपाः कामम् सोमपा इति सोमपाः काममव्यन् अव्यन्नित्यव्यन् यम् सुक्रतुम् धिषणे सुक्रतुमिति सुक्रतुम् धिषणे बिभ्रदष्टम् धिषणे इति धिषणे बिभ्रदष्टम् घनम् बिभ्रदष्टमिति बिभ्रदष्टम् धनम् वृत्राणाम् जनयन्त देवाः देवा इति देवाः यन्नो नुनकेः नकः प्रतानासु स्वराजम् स्वराजम् द्विता स्वराजमिति स्वराजम् द्विता तरहति तराति नृतापम् हरिष्ठाम् नृताममिति नृतामम् हरिस्थामिति हरिस्थाम् इनतापः सत्त्वाभिः इनतामयति इनतामः सत्त्वाभिर्यः सत्त्वाभिरिति सत्त्वभिः योः अशूषैः शूषैः पृथुद्रजाः पृथुद्रजा अमिनात् पृथुद्रजा इति पृथुद्रजाः अमिनादायोः आयुर्दस्योः दस्योरिति दस्योः सह वा अपृत्सु सह वेति सह वा पृत्सु तरणीः पृत्सुते पृथुत्सु तरणिर्नार्वा अर्वा व्यानशिः व्यानशी रोदासी व्यानशिरुति व्यानशिः रोदासी मेहना आह्वान् रोदासी इति रोदासी मेहना आह्वानिति मेहना आह्वान् भगो न कारे कारे हव्याः हव्यो मदीनाम् पितेव चारुः पितेवेति पिता इह चारुः सुहवाः सुहवो वयोधाः सुहवजते सुहवाः वयोधा इति वयोधाः धर्ता दिवः दिवो रजासः रजासस्पृष्टः पृष्ट ऊर्ध्वः ऊर्ध्वो रथाः रथो न वायुः वायुर्वसुभिः वसुभिर्नियुत्वा आन् वसुभिरिति वसुभिः नियुत्वानिति नियुत्वा आन् क्षपाम् वस्ता जनिता सूर्यस्य विभक्ता भागम् विभक्तेति विभक्ता भागम् धिषणे एव वाजम् धिषणे वेति धिषणा इव वाजमिति वाजम् शुनम् होवेम मघवा आनमिन्द्रामस्मिन् भरे नृतामम् वाजः सातौ शृण्वन्तमक्रमोतये समत्स्वघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् इन्द्रस्वाहा स्वाहा पिबतु यस्य सोमाः सोमा आगत्या तुम्राः आगत्येत्यागत्य तुम्रो वृषभः वृषभो मरुत्वानिति मरुत्वान् ओ रुव्यचाः रुव्यचाः प्रणतान् रुव्यचा इत्यो रुव्यचाः प्रणतामेभिः येभिरन्नैः अन्नैरास्य अस्य हविः हविस्तन्वाः तन्वा कामः मृध्याः मृध्याः आते ते सपर्यो जपसे सपर्यो इति सपर्यो जपसे युरज्मि यजोरणो अनुप्रतिवाह प्रतिवः सृष्टिम् प्रतिवयति प्रतिवाह सृष्टिमावाह
आवयत्यावाह इह त्वा धेयुः धेयुर्हरायः हरायः सुशिप्र सुशिप्रेते सुशिप्र पिबातु त्वा अस्य सुषोतस्य चारोः सुषोतस्येति सुहृतस्य चारोरिति चारोः गोभिर्मिमिक्षुम् दाधिरे सुपारमिन्द्रम् सुपारमिति सुपारम् इन्द्रम् ज्यैष्ठ्याय धायासे गृणाना इति गृणानाः मन्दानः सोमम् पपिवान् पपिवानति पपिवान् हृदेशन् समस्मभ्यम् पुरुधा गाः गा ईशन्येति ईशन्य इमं कामं मन्दया गोभिरश्वैश्चन्द्रवताराधासा पप्रथश्च स्वर्यवमतिभिस्तुभ्यं विप्रा इन्द्र आजवाहः कुशिकासो अक्रन् शुनं होवेम मघवानमिन्द्रामस्मिन् भरे दतामं वाजः सादौ शृण्वन्तमग्रमोदये समत्स्वघ्नन्तम् वृत्राणि सञ्चितं धनानाम् चर्षणे धृतं मघवानम् चर्षणे धृतमिति चर्षणे धृतम् मघवानमुक्ष्यम् मघवानमिति मघवानम् उक्ष्या अमिन्द्रम् इन्द्रम् गिरो बृहतेरभे अभ्यानोषत अनोषतेत्यहनोषत वावृधानम् पुरुहूतम् ववृधानमिति ववृधानम् पुरुहूतम् स्ववृक्तिभिः पुरुहूतमिति पुरुहूतम् सुरक्तिभिरमर्त्यम् सुरक्तिभिरते सुरक्तिभिः अमर्त्यम् जरहमानम् दिवे दिवयते दिवे शतक्रातुमिति शतक्रातुम् अर्णवम् शाकिनम् नरम् गिरो मे मयून्द्रम् उपायन्ते यन्ते विश्वतयुते विश्वताः वाजसनिम् वाजसनिमिते वाजसनिम् पूर्भिदम् पूर्भिदमिते पूर्भिदम् तूर्णीमप्तुरम् धामसाचम् अप्तुरमित्यपत्तुरम् धामसाचमभिषाचम् धामसाचमिति धामसाचम् अभिषाचम् स्वर्विदम् अभिषाचमित्यभिषाचम् स्वर्विदमिति स्वहाविदम् आकरे वसोः आकरजित्या आकरे वसोर्जरिता वनस्यते नेहसाः अनेहसस्तुभाः स्तुभ इन्द्राः इन्द्रो दुवस्यतीति विवस्वातः सदान आहि विप्रिजे सत्रासाहमभिमातिहनम् सत्रासः पिति सत्रासहम् अभिमादिहनम् स्तुहि अभिमादिहनमित्याभिमादिहनम् स्तुहे नृणामत्वा ओङ्गित्यो त्वा नृताहमम् गीर्भिः नृताममिति नृताहमम् गीर्भिरुक्षैः गीर्भिरिते गेभिः उक्षैरभि अभिप्रवीरम् वीरमर्चता सबाधयते सबाधाः सहासे पुरुमायो जिहीते पुरुमायजिते पुरुमायः जिहीते नमो अस्य प्रतिभाः प्रतिभ एकाः प्रतिभजते प्रतिभाः एका ईश इति ईशे पूर्वीरस्य अस्य निश्चिधाः निश्चिधो मर्त्ये एषु निस्सिधयते निःसिधाः मर्त्ये एष पुरो वसूनि पृथिवी बिभर्ते बिभर्ते इन्द्र आयद्यावाः द्याव ओषाधीरुतापाः आपो रजम् रक्षन्ति जीरजाः जीरजो वनानीति वनानि तुभ्यम् ब्रह्मानि गिराः गिरा इन्द्रतुभ्यम् सत्रा दधिरे हरिवः हरिवो जुषस्व हरिभजते हरिवः जुषस्वेति जुषस्व बोध्या आपिरपासः
अवासो नूतानस्य सखे वसो वसो जरुद्रभ्याः वसो इति वसो जरुद्रभ्यो वजाः जरुद्रभ्ययते जरुद्रभ्याः वयोधाः धा इति धाः इन्द्रः मरुत्वः मरुत्व इह पाहि सोमं यथा शार्याते अपीपः सुतस्येति सुतस्य तव प्रणीते तव प्रणीते प्रणीते तव शूरशर्मन्नाविवासन्ति विवासन्ति कवजः सुयज्ञा इति सुयज्ञाः स वावशान इह पाहि सोमं मरुद्भिरिन्द्र मरुद्भिरिते मरुद्भिः इन्द्रसखेभिः सखेभिः सुतन्नाः न जितिहितः जातं यत्त्वा परि देवा अभूषन्महे भराय पुरुहूत विश्वे पुरुहूतेति पुरुहूत विश्व इति विश्वे अप्तूर्ये मरुतः अप्तूर्येत्यपतूर्ये मरुत आपिरेषः येषो अमन्दन्निन्द्रमनो अनुदातिवाराः दातिवारा इति दातिवाराः तेभिः साकं पिबतो वृत्रघातः सुतं वृत्रघातयते वृत्रघातः सुतं सोमं दाशुषस्वे सधस्थयते सधस्थे इदं हि ह्यनो अन्वोजसा सुतं राधानां पत इति पते पिबातो त्वा अस्य गर्वणः गिर्वन इति गिर्वणः यस्ते ते अनुस्वधामसहत् असत्सुते नियच्छ तन्वा अमिति तन्वम् सत्त्वा त्वाममत्तु सोम्यमिति सोम्यम् प्रते ते अश्नोतु कुक्ष्योः प्रेन्द्र इन्द्रब्रह्मणा शिराः शिर इति शिराः प्रबाहो बाहु इति बाहु शूरराधासे इति राधासे धानावन्तम् धानावन्तमिति धानावन्तम् करम्भिनामपोपवन्तम् अपोपवन्तमुक्षिणम् अपोपवन्तमित्यपोपवन्तम् उक्षिणमित्युक्षिणम् इन्द्रप्रातः प्रातर्जोषस्व जुषस्वनः नजतिहितः पुरोलाशम् पदत्यम् जुषस्वेन्द्र इन्द्रागूरस्व आगूरस्व गुरस्व चेति च तुभ्यम् हव्यानि सिस्रत इति सिस्रते पुरोलाशम् च नः नो घसाः घसो जोषया गिराः गिरश्च च नः नयतिहितः वधूयुरिव जोषाणाम् वधूयुरिवेति वधूयुः इव योषाणामिति योषाणाम् पुरोलाशम् सनश्रुत प्रातः सावे सनश्रुतेति सनश्रुत प्रातः सावे जोषस्व प्रातः सावयति प्रातः सावे युरस्वनः नयतिहिनः इन्द्रक्रतुः क्रतुर्हि ते बृहन्निति बृहन् माध्यन्दिनस्य सवानस्य धानाः पुरोलाशहमिन्द्र कृष्वेह इह चारुमिति चारुम् प्रयत् यत्स्तोता जरिता तोर्न्यर्थो वृषायमानः तोर्न्यर्थ इति तोर्नि अर्थः वृषायमान वृषयमान इति वृषायमानः गीर्भिरिते गेभिः ईट्ट इति इट्टे
तृतीये धानाः धानाः सवहने पुरुष्टुत पुरोलाशम् पुरुस्तुते ते पुरुस्तुत पुरोलाशमाहूतम् आहूतम् मामहस्व आहूतमित्याहूतम् मामहस्व नः ममहस्वेति ममहस्व नजति नः ऋभुवन्तम् वाजावन्तम् ऋभुवन्तमित्युभुवन्तम् वाजावन्तम् त्वा वाजावन्तमिति वाजवन्तम् त्वा कवे प्रयस्वन्तः प्रयस्वन्त उपाशिक्षेम शिक्षेम धीतिभिः धीतिभिरिते धीतेभिः पूषन्वते एते पूषन्वतयते पूषन्वते ते चक्रमा करम्भम् हरिवते हरिवते हर्यश्वाय हरिवतयते हरिवते हर्यश्वाय धानाः हर्यश्वायेति हरि अश्वाय धाना इति धानाः अपोपमध्ये सगानो मरुद्भिः सगानगिति सगानः मरुद्भिः सोमम् मरुद्भिरिते मरुद्भिः सोमम् वृत्रः शूर वृत्रहेति वृत्रः शूरविद्वान् विद्वानिति विद्वान् प्रतिधानाः धाना भरततूयामस्मै पुरोलाशम् वीरतामाय नृणाम् वीरतामायेति वीरतामाय नृणामिति नृणाम् दिवे देवे सदृशीः दिवे देवयते दिवे दिवे सदृशीरिन्द्र सदृशीरिति सदृशीः तुभ्यम् वर्धन्तु त्वा सोमपेजाय धृष्णो सोमपेजायेति सोमपेजाय धृष्णो इति धृष्णो इन्द्र पर्वता बृहता रथेन वामीरिषाः आवाहतम् वहतम् सुवीरा इति सुवीराः वीतम् हव्यान्यध्वरेषु अध्वरेषु देवा वर्धेषाम् गेर्भिरिते गेभिः राजा मदन्ते तिष्ठासु सुकम् कम् मघवन्निति मघवन् मा परागाः गाः सोमस्य नु त्वा सुषुतस्य यक्षि सुषुतस्येति सुहृतस्य यक्षीति यक्षि पितुर्न पुत्रः सिचमाराभे रभेते इन्द्र स्वारिष्ठजा गिरा शचीवः शचीवयते शचीवः शंसा अध्वर्यो अध्वर्यो यत्यध्वर्यो प्रति मे गृणीः इन्द्राय वाह कृणवाव जुष्टमिति जुष्टम् इदम् बर्हिर्यतमानस्य सीताथ अथा च भूदुक्षमिन्द्राय शस्तमिति शस्तम् जायेत् इदस्तम् अस्तम् मघवन्निति मघवन् सेत् इदु योनिः ऊङ्गित्यो योनिस्तत् तदित् इत्वा युक्ता हरहयो वहन्तु यदा कदा च सुनवाम सोममग्निः अग्निष्ट्वा दूतो धन्वात्यच्छ परा आजाहि याहि मघवन्निति मघवन् आच याहि इन्द्रभ्रातः भ्रातरुभयत्र आदे ते अर्थमित्यर्थम् यत्र रथस्य बृहतो निधानम् विमोचनम् निधानमिति निधानम् विमोचनम् वाजिनः विमोचनमिति विमोचनम् वाजिनो रासाभस्येति रासाभस्य
अपा सोमम् सोममस्तम् अस्तामिन्द्र प्रजाहि याहि कल्याणीः कल्याणीर्जाया जाया सुरणम् गृहे सुरणमिति सुरणम् गृहेते तयिति ते यत्रार्थस्य बृहतो निधानं विमोचनं वाजिनो दक्षिणावत् दक्षिणावत् इमे भोजा अङ्गीरसः अङ्गीरसो विरूपाः विरूपा दिवः विरूपा इति विरूपाः दिवस्पुत्रासाः पुत्रासो असुरस्य वीराः वीरा इति वीराः विश्वामित्राय ददातो मघानि सहस्रसावे सहस्रसावजते सहस्रसावे प्रतिहरन्ते चिरन्त आयुः आयुरित्यायुः रूपं मघवा रूपमिति रूपं मघवा वो भवेति मघवा वो भवेति मायाः कृण्वानस्तन्वम् तन्वा अम्परि परिस्वामिति स्वा त्रिर्यत् यद्दिवः दिवः परिमुहूर्तम् आगात् स्वैर्मन्त्रैः मन्त्रेण ऋतुपाः अनृतपा इत्यनृतपाः ऋतवा महाङ्ऋषिः ऋषिर्देवताः देवजूतः देवता इति देवजाः देवजूतोस्तब्धात् देवजूतचिति देवजूतः अस्तब्धात् सिन्धुमर्णवम् ऋजक्षा इति ऋजक्षाः विश्वामित्रो यदवाहत् सुदासमप्रीयायत सुदासमिति सुदासम् अप्रीयायत कुशिकेभिरिन्द्राः इन्द्र इतीन्द्राः हंसा इव कृणुथ हंसा इवेति हंसाः इव कृणुथ श्लोकमद्रेभिर्मदन्तः अद्रेभिरित्यद्रेभिः मदन्तो गीर्भिरध्वरे गेर्भिरिते गेभिः अध्वरे सुते सचेति सचा देवेभिर्विप्राः विप्रार्षयः ऋषयो निरक्षसः ऋक्षसोऽपि ऋक्षसचति ऋक्षसः विबध्वम् कुशिकाः सोम्यम् मध्विति मधु उपप्रेता इदकुशिकाः चेतजध्वमश्वम् राये मुञ्चता सुदासाः सुदासयति सुदासाः राजा वृत्रम् जङ्घनत् प्रागपाक अपाकुतः उतकथा अथा यजाते पर पृथिव्या इति पृथिव्याः इमे रोदसी उभे उभे अहम् उभे इत्युभे अतुस्तवमित्यतुस्तवम् विश्वामित्रस्य रक्षति ब्रह्मेदम् इदम् भारतम् जनमिति जनम् विश्वामित्रा अरासत ब्रह्मेन्द्राय इन्द्राय वज्रणे इति वज्रणे करदित् इन्नाः न सुराधासगते सुराधासः किन्ते ते कृण्वन्ति कीकाटेषु गावो न आशिरम् दुह्रे आशिरमित्याशिरम् दुह्रेण न तपन्ति घर्ममिति घर्मम् आनाः नो भरप्रमहकन्दस्य वेदाः प्रमाकन्दस्येति प्रमहकन्दस्य वेदो नैचाशाखम् माघवन् नैचाशाखमिति नैचाशाखम् मघवन् मघवन्निति मघवन् रन्धया नः नजते नः
ससर्परैरमहतिम् अमातिम् बाधमाना बृहन्मिहिमाय मिमाय जमदग्निदत्ता जमदग्निदत्तेति जमदग्निदत्ता आसूर्यस्य सूर्यस्य दुहिता दहतान तदान श्रवो देवेष्वमृतम् अमृतामधुर्यम् अधुर्यमित्याधुर्यम् ससर्परैराभरत् अभरत्तूयम् तूयामेभ्यः येभ्योऽधिश्रवाः श्रवः पाञ्चाजन्यासु कृष्टिषु पाञ्चाजन्यास्विति पाञ्चजन्यासु कृष्टिष्विति कृष्टिषु सा भक्ष्या नव्यम् नव्यमायुः आयुर्दधानायाम् याम् मे परस्थिजमदग्नजाः परस्थिजमदग्नजो तदुः परस्थिजमदग्नज इति परस्थिजमदग्नजाः ददुरिति ददुः स्थिरौ गावौ भवताम् वीळुरक्षाः रक्षो मेषा ईशावि विवर्हि बर्हि मा युगम् विशारि शारीति शारि इन्द्रः पातल्ये ददताम् पातल्ये इति पातल्ये ददताम् शरीतोररिष्टनेमे अरिष्टनेमे अरिष्टनेमयत्यरिष्टनेमे अभिताः नः सतस्वेति सतस्व बलम् देहि तनूषु नः नो बलम् इन्द्रानलुत्सु अनलुत्सूनः अनलुत्स्वित्यानलुत्सु नयति नः बलम् तोकाय तनः जाय जीवसे त्वम् हि बालदाः बलदा असि बलदा इति बलदाः असीत्यसि अभिव्ययस्व खदिरस्य सारमोजाः ओजो देहि स्पन्दने शिंशपायामिति शिंशपायाम् अक्षावीळो वीळिता वीळो इति वीळयस्व यामातस्मात् अवाजीहिबः जीहिबो नः नयति नः अयमस्मान् वनस्पतिर्मा मा च रीर्षत् स्वस्त्या गृहेभ्य आवसै अवसा आविमोचनात् अवसा इत्यावसै आविमोचनात् विमोचनात् इन्द्रोतिभिः ऊतिभिर्बहुलाभिः ऊतिभिरित्योतिभिः बहुलाभिर्नः नो अद्य याच्छ्रेष्ठाभिः याच्छ्रेष्ठाभिर्मघवन् याच्छ्रेष्ठाभिरिति याश्रेष्ठाभिः मघवञ्छूर मघवन्नते मघवन् शूरजिन्व जिन्वेति जिन्व योनाः नो द्वेष्ट्यधारः अधारः सः सस्वहदीष्टयम् यमुद्विष्मः ओङ्गित्यो द्विष्मस्तम् तमुप्राणः ओङ्गित्यो प्राणो जाहातु जहात्विदेहजहातु परशुम् चिहित चेद्वे वितापते तपदशिम्बलम् चिहित चेद्वे विवृश्यते वृश्चते पृश्चते उखाचीत् चिदिन्द्र इन्द्र येषन्ते प्रयस्ताफेनम् प्रयस्ते प्रायस्ता फेनामस्यते अस्यतेत्यस्यते न साजागस्य चिकिते जनासो लोधम् नायन्ते नयन्ति पशुमन्यमाना इति मन्यमानाः नावाजिनम् अवाजिनम् वाजिना हासयन्ति न गर्दभम् पुरो अश्वान्नयन्ते नयन्ते इम इन्द्रभरतस्य पुत्रा आपवित्वम्
अपवित्वम् चेकितुः अपवित्वमित्यपवित्वम् चिकितुर्न प्रापित्वम् प्रपित्वमिति प्रपित्वम् हिन्वन्त्यश्वम् अश्वमरानम् अरानन्न न नित्यम् नित्यं ज्या आवाजं ज्या आवाजम् परि ज्या आवाजमिति ज्या आवाजम् परिनयन्ति नयन्त्याजौ आजावित्याजौ इमम् महे महे विदध्याय शोषम् शोषम् शश्वत् शश्वत्कृत्वाः कृत्वा ईड्याय प्रजभ्रुः जभ्रुते जभ्रुः शृणोतु नः नोदम्येभिरणीगैः शृणोत्वग्निः अग्निर्दिव्यैः दिव्यैरदस्रः अदस्रयत्यदस्रः मही महे महे दिवे दिवे अर्चा पृथिव्यै कामाः कामो ओमे इच्छन् च चरति प्रजानन्निति प्रजानन् यजोर्ह स्तोमे विदथे एषु देवाः सपर्यवो मादयन्ते सतायोः आयोरित्यायोः युवोर्ऋतम् रोदसी सत्यम् रोदसी इति रोदसी सत्यमस्तु अस्तु महेशुनाः स्वीतिषु नः सुपिताय प्रभूतम् भूतमिति भूतम् इदम् दिवे नमो अग्ने पृथिव्यै सपर्यामि प्रजासा यामि रत्नमिति रत्नम् उतो जित्युतो वाम् पूर्व्या आविविद्ररता परि आविविद्रयत्या आविविद्रे ऋता आवरी रोदसी ऋतापरे यद्रतापरे रोदसी सत्यवाचाः रोदसी इति रोदसी सत्यवाचयते सत्यवाचाः नरश्चित् चिद्वाम् समिथे शूरासातौ समिथ इति संमिथे शूरासातो ववन्दिरे शूरासाताविति शूरासातो ववन्दिरे पृथिवी विहितानाः वेदाना इति वेदानाः को अद्धा वेदकः क इह प्रवोचद्देवान् अच्छा आपथ्या पथ्या कासम् समेति येतीत्येति तदुश्रयेषामवमा सदा अंसि परेषु या गुह्येषु व्रतेष्विति व्रतेषु कविर्नृचक्षाः नृचक्षा नृचक्षा इति नृचक्षाः अभिषेये सीमचष्टा ऋतस्य यो न विघृते मदन्ति विघृते इति विघृते मदन्ति इति मदन्ति चक्राते सदानम् चक्राते इति चक्राते सदानम् यथा वेः समानेन क्रतुः न संविधाने इति संविधाने समान्या विजुहुते दूरे अन्ते विजुहुते इति विजुहुते दूरे अन्ते ध्रुवे दूरे अन्ते इति दूरे अन्ते ध्रुवे पदे तस्थतुर्जागरूके इति जागरूके उत स्वता युवती भवन्ति युवती इति युवती भवन्ति भवन्ति इति भवन्ति आदुब्रुवाते ॐ ब्रुवाते मिथुनानि ब्रुवाते इति ब्रुवाते मिथुनानि नामेति नाम विश्वेत् इदेते एते जनिमा एते इत्येते जनिमासम् संविविक्तः विक्तो महो देवान् बिभ्राति न बिभ्राति इति बिभ्राति न व्यथेते व्यथेते इति व्यथेते
एतद्ध्रुवम् ध्रुवम् पत्यते पत्यते विश्वम् विश्वमेकम् एकम् चरत् चरत्पतत्रे पतत्रिविशोहनम् विशोहनम् विजातम् जातमिति जातम् स्तना पुराणम् पुराणमधि अध्येमि येम्यारात् आरान्महः महः पितुः पितुर्जानितुः जनितुर्जामि जामि तत् तन्नाः नयति नः देवासो यत्र यत्र पणिताराः पनितार एवैरुरौ उरौ पथि पथिव्युहुते व्युहुते तस्थुः व्युहुत इति विहुते तस्थुरन्तः अन्तरित्यन्तः इमम् स्तोमम् रोदसी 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 इति रोदसी प्रब्रावीमि ब्रवीम् ऋदूतराः ऋदूतराः शृण्वन्नग्निजिह्वाः अग्निजिह्वाजित्यग्निजिह्वाः मित्रः सम्राजाः सम्राजो वरुणः सम्राजगिति सम्राजाः वरुणो युवानः युवान आदित्यासाः आदित्यासः कवयाः कवयः पप्रधानाः पप्रधाना इति पप्रधानाः हिरण्यपाणिः सविता हिरण्यपानिरिति हिरण्यपानिः सविता सुजिह्वः सुजिह्वः स्त्रिः सुजिह्वयते सुजिह्वः त्रिरादिवः आदिवः दिवो विदथे विदथे पत्यहमानः पत्यहमान इति पत्यहमानः देवेषु च सवितः सवितः श्लोकम् सवितरितिः सवितः श्लोकमश्रेः अश्रेरात् आदस्मभ्यम् अस्मभ्यमासुः आसुः सुपसर्वता आतिम् सर्वता आतिमिति सर्वता आतिम् सुकृत्सोपानिः सुकृतिते सुकृत् स्वानिः स्ववाहन् स्वानिरिति स्वपानिः स्ववाङ्कृतावा स्ववानिति स्वावान् कृता वा देवः कृतवे कृतवा देवस्त्वष्टा त्वष्टावासे अवासे तानि नः नोधात् धातुति धात् पूषन्वन्तारभव पूषन्वन्तगिते पूषन्वन्ताः रभवो मारजध्वम् मारजध्वमोर्ध्वग्रावानः ऊर्ध्वग्रावानो अध्वरम् ऊर्ध्वग्रावानजित्योर्ध्वग्रावानः अद्धरमः तष्ट अदष्टेत्यातष्ट विद्युद्राथा मरुताः विद्युद्राथाजिते विद्युद्राथाः मरुता ऋष्ट्यमन्ताः ऋष्ट्यमन्तो दिवः ऋष्ट्यमन्तजिद्रष्ट्यमन्ताः दिवो मर्याः मर्या ऋतजा आहताः ऋतजा आता अयासाः ऋतजा आताजित्ऋतजा आताः अयासजित्ययासाः सरस्वती शृणवन् यज्ञजा आसः यज्ञजा आसो धाता धाता रजिम् रजिम् सह वीरम् तुरासः सह वीरमिति सह वीरम् तुरास इति तुरासः विष्णुम् स्तोमा आसः स्तोमा आसः पुरुदस्मम् पुरुदस्ममर्काः पुरुदस्ममिति पुरुदस्मम् अर्का भगस्येव भगस्येव कारिणाः भगस्येवेति भगस्य इव कारिणो यामानि यामानिक्मन् मन्निरिक्मन् उरुक्रमकाकुहः उरुक्रमयत्योरुक्रमः ककुहो यस्य पूर्वेः पूर्वेर्न मर्धन्ते मर्धन्ति युवतजाः युवतजो जनित्रेः जनित्रेरितजनित्रेः इन्द्रो विश्वैः विश्वैर्वीर्यैः वीर्यैः पत्यमानः पत्यमान उभे उभे आपप्रौ उभे इत्युभे आपप्रौ पप्रौ रोदासी रोदासी महित्वा रोदासी इति रोदासी महित्वेति महित्वा पुरन्दरो वृत्रः पुरन्दरजते पुरन्तरः वृत्रः धृष्णुषे एनः वृत्रहेति वृत्रः धृष्णुषे एनः सङ्ग्रभ्य धृष्णुषे एन जते धृष्णुषे एनः सङ्ग्रभ्य आनः सङ्ग्रभ्येति सङ्ग्रभ्य न आभार आभार भराभूरि भूरि पश्वः पश्वजते पश्वः नासत्या मे पितरा पितरा बन्धुवृक्षा बन्धुवृक्षा सदात्यम् बन्धुवृक्षेति बन्धुवृक्षा सदात्यामश्विनोः
सदात्या अमिति सदात्यम् अश्विनोश्चारु चारुनाम नामेति नाम युवं हि स्थः स्थो राजितौ रजितौ नाह रजितापिति रजितौ नो रजीनां दात्रं रक्षेथे रक्षेथे अकावैः रक्षेथे इति हि रक्षेथे अकावैरदब्धा अदब्धेत्यदब्धा महत्तत् तद्वाह वः कवयः कवयश्चारु चारुनाम नाम यत् यद्ध देवाः देवा भवत विश्व इन्द्रे इन्द्र इति इन्द्रे सखा ऋभुभिः ऋभुभिः पुरुहूत ऋभुभिर्त्रिभुभिः पुरुहूत प्रजेभिः पुरुहूतेति पुरुहूत प्रजेभिरिमाम् धियम् सातजे तक्षत सक्षता नः नजितिः नः अर्यमानाः नो अदितिः अदितिर्यज्ञयासः यज्ञयासो दद्धानि दब्धानि व्रतानि योतः नः नो अनपत्यानि गन्तोः प्रजावान्नः प्रजावानिति प्रजावान् नः पशुमान् अस्तु पशुमानिति पशुमान् अस्तु गातुरिति गातुः देवानां दूतः पुरुधः प्रसूतः प्रसूतो नागान् प्रसूतजिति प्रसूतः अनागान्नः नो वोचतु सर्वतातेति सर्वतात शृणोतु नः पृथिवी द्यौरुता उतापाः आपः सूर्यो नक्षत्रैरुरु उर्वा अन्तरिक्षमित्यन्तरिक्षम् शृण्वन्तो नः नो वृषाणः पर्वतासो ध्रुवक्षे एमासः ध्रुवक्षे एमास इलाजा ध्रुवक्षे एमास यति ध्रुवाक्षे एमासः इलाजा मतन्त इति मतन्तः आदित्यैर्नाः नो अदितिः शृणोतु यच्छन्तु नः नो मरुताः शर्मा भद्रमिति भद्रम् सदा सुगः पीतुमान् अस्तु पितुमानिति पितुमान् अस्तु पन्था मध्वाः देवा ओषाधीः पिपृक्तेति पिपृक्ता भगो मे अग्ने सख्येन न मृध्या उद्राजः राजो अस्यां सदानं पुरुक्षोरिति पुरुक्षोः सदस्व हव्यासं समिषाः इशो ओदितिः अस्मद्र्या अक्सं सम्मीमीः मेहि श्रवांसि विश्वाङ् अग्ने पृत्सुतान् पृत्स्युते पृथुसु तान् जेषि शत्रूणः अहा विश्वा सुमना दीदिः सुमना इति सुमनाः दीदिः नः नयतीनः उषसः पूर्वा अध यद्व्यूषुर्महत् व्यूषुरिति ऊषुः महद्वि विजग्ने अक्षरम् पदे गोरिति गोः व्रता देवानामुपनु प्रभूषन् महत् प्रभूषन्निति प्रभूषन् असुरत्वमित्यसुरत्वम् एकमित्येकम् मोषूणाः मो इति मो स्वितिसु मो अत्र जुहुरन्त देवा मा पूर्वे अग्ने पितरः पदज्ञाः इति पदज्ञाः पुराण्योः सद्मानोः केतुः
केतुरन्तः अन्तर्महत् महद्देवानामसुरत्वमेकम् विमे मे पुरुत्रा पुरुत्रापादयन्ति पुरुत्रेते पुरुत्रा पतजन्ति कामाः कामाश्रमे शम्यच्छ अच्छाहदीद्ये दीद्ये पूर्व्यानि पूर्व्यानीति पूर्व्यानि समिद्धे अग्नौ समिद्ध इदसां युद्धे अग्नावृतम् ऋतमित् यद्वहदेम वदेम महत् महद्देवानामसुरत्वमेकम् स्मानो राजा राजा विभृतः विभृतः पुरुत्रा विभृत इति विभृतः पुरुत्राशये पुरुत्रेते पुरुत्रा शये शयासु शयासु प्रयुहुतः प्रयुतो वना प्रयुत इति प्रयुतः वनानु अन्वित्यनु अन्या वत्सम् वत्सम् भरहति भराति क्षेति क्षेति माता माता महत् महद्देवानामसुरत्वमेकम् आक्षित्पूर्वासु आक्षिदित्याक्षित् पूर्वास्वपहराः अपहरा अनूरुत् अनूरुत् सद्यः सद्यो जातासु जातासु तरुह्णीषु तरुह्णीष्वन्तः अन्तरित्यन्तः अन्तर्वहतीः सुपते अन्तर्वातीरित्यन्तः वातीः सुपते अप्रावीताः अप्रावीता महत् अप्रावीता इत्यप्रावीताः महद्देवानामसुरत्वमेकम् शजुः परस्तात् परस्तादध अधनो नुद्विमाता विमाता बन्धनः विमातेति द्विमाता अबन्धनश्च हरति चरति वत्सः वत्स एकाः एक इत्येकाः मित्रस्य तावरोहणस्य व्रतानि व्रतानि महत् महद्देवानामसुरत्वमेकम् द्विमाता होता द्विमातेति द्विमाता होता विदथेषु विदथेषु सम्राट् सम्रालनो सम्रालति सम्राट् अन्वग्रम् अग्रम् चरहति चराति क्षेति क्षेति बुध्नः बुध्नयति बुध्नः प्ररण्यानि रण्यानि रण्यवाचाः रण्यवाचो भरन्ते रण्यवाचयति रण्यवाचाः भरन्ते महत् महद्देवानामसुरत्वमेकम् शूरस्येव युध्यातः शूरस्येवेति शूरस्य इव युध्यातो अन्तमस्य अन्तमस्य प्रतीचीनम् प्रतीचीनम् ददृशे ददृशे विश्वम् विश्वमायत् आयदित्यायत् अन्तर्मतिः मतिश्च हरति चरति निश्चिधम् निश्चिधम् गोः निश्चिधमिति निःसिधम् गोर्महत् महद्देवानामसुरत्वमेकम् निवेवेति वेवेति पलितः पलितो दूतः दूत आसु आस्वन्तः अन्तर्महान् महांश्च हरति चरति रोचनेन रोचनेनेति रोचनेन पुपोंषि बिभ्रात् बिभ्रातभि अभिनाः नो विचष्टे चष्टे महत् महद्देवानामसुरत्वमेकम् विष्णुर्गोपाः गोपाः परमम् परमम् पाति पाति पाथाः पाथः प्रिया प्रिया धामा आदि धामा अन्यमृता अमृता दधानः दधान इति दधानः अग्निष्टा ता विश्वा विश्वा भुवनानि भुवनानि वेद वेद महत् महद्देवानामसुरत्वमेकम् नाना चक्राते चक्राते यम्या चक्राते इति चक्राते यम्या आपपोंषि पपोंषि तयोः तयोरन्यत् अन्यत् रोचाते रोचहते कृष्णम् कृष्णमन्यत् अन्यदित्यन्यत् श्यावी च यत् यदरुषि अरुषि च स्वसारौ स्वसारौ महत् महद्देवानामसुरत्वमेकम् माता च यत्र यत्र दुहिता दुहिता च धेनो धेनो सा वर्तुघे धेनो इति धेनो सवर्तुघे धापयेते सवर्तुघे इति सवर्तुघे धापयेते समीची धापयेते इति धापयेते समीची इति समीची ऋतस्य ते सदासि ते इति ते सदासीले ईले अन्तः अन्तर्महत् महद्देवानामसुरत्वमेकम् अन्यस्य वत्सम् वत्सम् रिहति रिहति मिहिमाय हिमाय कजा कजा भुवा भुवानि
निदाधे दधे धेनुः धेनुरूधाः ऊधयत्यूधाः ऋतस्य सा पयासा पयासा पिन्वत अपिन्वते ला इला महद महद्देवानामसुरत्वमेकम् पत्या वस्ते वस्ते पुरुरूपा पपुंषि पुरुरूपेति पुरुरूपा पपुंस्योद्ध्वा ऊर्ध्वा तस्थौ त्र्यविं रेरिहान त्यविमिति त्रि अविं रेरिहानेति रेरिहान ऋतस्य सात्मवि विचारामि चरामि विद्वान् महद्देवानामसुरत्वमेकम् पदे एपदिहीते पदे जिवेति पदे इहिवा निहीते रस्मे निहीते इति निहीते दस्मे अन्तः अन्तस्तयोः अन्तरित्यन्तः तयोरन्यत् अन्यद्गुह्यम् गुह्यामाविः आविरन्यत् अन्यदित्यन्यत् सध्रेचीनापथ्या आसा सा विषूची महद्देवानामसुरत्वमेकम् आधेनवाः धेनवो धुनजन्तामशश्वेः अशश्वेः सपर्दुघाः शशयाः सपर्दुघायते सपहातुघाः शशया अप्रादुग्धाः अप्रादुग्धायत्यप्रादुग्धाः नव्याः पतजाः नव्या इति नव्याः युवतयो महद्देवानामसुरत्वमेकम् अन्यासु वृषभो रोरावीति सः सो अन्यस्मिन् यूथेनि निदाधाति रेताः रेत इति रेताः स हि क्षपावान् सः क्षपावानिति क्षपावान् स भगः सः स राजा महद्देवानामसुरत्वमेकम् वीरस्य नो स्वश्यम् जनासः स्वश्यमिति सो अश्वम् जनासः प्रानो वोचाम विदुः विदुरस्य अस्य देवा इति देवाः शोलायुक्ताः पञ्चावाहन्ति पञ्चेति पञ्च आवाहन्ति वहन्ति महद्देवानामसुरत्वमेकम् देवस्त्वष्टा सविता विश्वरूपः पुपोष विश्वरूपयते विश्वरूपः पुपोष प्रजाः पूरुधा प्रजा इति प्रजाः गुरुधा जजानेति जजान इमा च विश्वा भुवानान्यस्य अस्य महद्देवानामसुरत्वमेकम् मही इति मही समैरत् ऐरच्चम्बा समीची उभे समीची इति सामीची उभे उभे इत्युभे ते इति ते अस्य वसुहनान्यष्टे इति निरष्टे शृण्वे वीरो विन्दमानो वसूनि महद्देवानामसुरत्वमेकम् इमाम् च नः पृथिवीम् विश्वधा इति विश्वधायाः उपक्षेति हितमित्रो न राजा पुरःशदः सर्मशदो न वीरा महद्देवानामसुरत्वमेकम् निश्चिद्वारीस्ते निश्चिद्वारीरते निःश्चिद्वारीः ओषाधीः ओषाधीरुतापो ओरयन्त इन्द्र पृथिवी बिभर्ते सुखा आयस्ते ते वामभाजाः वामभाजस्याम वामभाजयते वामभाजाः स्याम महद्देवानामसुरत्वमेकम् हरिः ओम् इति तृतीयाष्टके तृतीयोऽध्यायः। ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ.
ஸ்ரீ ஆச்சாரியர்களுடைய பரிபூர்ண அனுகிரகத்தோடு இந்த ஆஸ்திக தர்மம் என்றுதான் இந்த ஸ்தாபனமானது ஆஸ்திக மகாஜனங்கள் அனைவருக்கும் பலவிதமான சத்காரியங்களில் ஈடுபடும்படியாக பிரேரணை பண்ணி வருது. அந்த ரீதியில் முக்கியமாக நமக்கு சந்தியாவந்தனமானது ரொம்ப முக்கியமானது. ஸ்ரீ ஆச்சாரியருடைய உத்தரவின் பேரில் திராவிட சம்பிரதாயம் தமிழ், சமஸ்கிருதம், மலையாள மொழிகளிலும், ஆந்திர சம்பிரதாயம் தமிழ், சமஸ்கிருதம், தெலுங்கு லிபிகளிலும் இந்த புஸ்தகமானது வெளியிடப்பட்டுள்ளது. மேலும் இந்த கர்மாக்களை செய்வதற்கு பஞ்சாங்கம் மிகவும் முக்கியமானது. அந்த பஞ்சாங்கமானது வாக்கிய முறைகளிலும் திருக்கணித முறைகளிலும் கணிக்கப்பட்டு பாரம்பரியமாக வருகிறது. அது நாம் இருக்கும் இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ அல்லது சமீபத்திய இடத்தின் சூரிய உதயத்தை மையமாக கொண்டோ கணிக்கப்பட்டு இருந்தால்தான் சரியான ஒரு அது கணிதமானது பூர்ணமாக இருக்கும் என்பதனால் நமது ஆஸ்திக தர்மம் பப்ளிகேஷன் மூலமாக இந்தியாவின் முக்கிய நகரங்களான சென்னை, மும்பை, டெல்லி, கல்கத்தா, பெங்களூர், ஹைதராபாத் மற்றும் கோயம்புத்தூர், மதுரை, தஞ்சாவூர் போன்ற நகரங்களுக்கும் சேர்த்தும் 9 இடங்களுக்காக இந்த பஞ்சாங்கம் கணிக்கப்பட்டு கடைகளிலும் ஸ்தாபனங்களிலும் மட்டங்களிலும் மேலும் நேரடியாகவும் விற்பனை செய்து வருகிறோம். அனைவரும் அதனை பெற்று கர்மாக்களை சரிவர செய்யுமாறு கேட்டுக்கொள்கிறோம். அனைவரும் ஆஸ்திக தர்மம் .org என்னும் இணையதளத்தின் மூலமாக நாம் அதில் இருக்கக்கூடியதான விஷயங்களை பெற்றுக்கொண்டு மேலும் சந்தேகங்கள் இதற்கு 9940100056 என்ற நம்பருக்கு வாய்ஸ் மெசேஜ் செய்து வாட்ஸ்அப் மூலமாக வாய்ஸ் மெசேஜ் செய்து தங்களுடைய சந்தேகங்களை போக்கிக் கொண்டு இந்த இணையதளத்தின் மூலமாக வெளியிடப்பட்டுள்ள ஆவணிவட்ட சங்கல்பம், தர்ப்பண சங்கல்பங்கள், விரத பூஜா சங்கல்பங்களையும் பெற்று அனைவரும் கர்மாக்களை செய்வோம், பலனை அடைவோம், பிறவி பயனை அடைவோமாக. ஹரஹர சங்கர, ஜெய் ஜெய் சங்கரா.